ಏನು ಬಾ ಆಚಾರ್ಯ ಬಂದಪ್ಪ धीमहि धियो यो नः प्रचोदयात् ओमापज्योतिरसमृतं ब्रह्मभूर्भुवस्वरं श्रीमन्महागणाधिपतये नमः. ಪಕ್ಷದ ಕೊಟ್ಟ ಇಲ್ಲಿ ಕೂದಲು ಹಾಕಂತೆ ಇವರಿಬ್ಬರಿಗೆ. श्रीमन्महागणाधिपतये नमः. सुमकस्येकदन्तस्य कपिलोकजगरणिकः लम्बोदरस्य विकटो विघ्ननाशगणाधिपः धूम्रकेतुर्गणाध्यक्ष बालचन्द्रगजाननः. द्वादशैतानि नामानि यपठ शृणुयादपि विद्यारम्भविवाहे च प्रवेशनिर्गमे तथा सङ्ग्रामे सङ्कटश्चैव विघ्नस्य न जायते. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये. अभीष्टार्थसिद्ध्यर्थं पूजितो सुरासुरे. आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति. पर्जन्यो वा अपामायतनम् आयतनवान् भवति. यः पर्जन्यस्यायतनं वेद आयतनवान् भवति. आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति.